आगे जय जगन्नाथ। हरि बोला, हरि हरि बोला, हरि हरि बोला। हरि बोला, हरि हरि बोला, हरि हरि ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभा नित्यप्रयुक्तेन वेद एव सदा पठेत्। ओम हरिः ओम आनो भद्राः लतवो यन्तो विश्वातो नवधासो अपरीतास उद्भिदः देवानो यथा सादामिद्ब्रोहे आसन्नप्रायवो रक्षितारो दिवे दिवे देवावेदा हो महे भयं भयं विक्रमादितं नक्षामश्रीधम्मं अर्यराणं वारुणक्तु सोमः। हरि बोला, हरि हरि बोला, हरि हरि बोला। स्वस्ताय स्वस्ति नः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टानेमिः स्वस्ति नो बृहस्पतिर्दधातु रोषांशुभामारुतः वृष्टिमातरः शुभय्यावानो विदधे शोमयः अग्नियो मानवः शोरचक्षसो विश्वेनो देव अवसादमन्यः भद्रं कर्णेभिः शृणुयावदेवात्म हस्तनो भृत्यसे महिदेवहितं यदायोः शतमिन्नो शारदो अन्तिदेव यत्रायश्चक्रारसं तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो वर्यारि ऋषराजर्गन्तोः आदित्यौरः शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेध्वीयतो यतः कुर्प्रजाभ्यो वयं नः वासभ्यः ओम हरिः ओम।